ॐ श्रीकृष्णाय परब्रह्मणे नमः। अत श्रीमन्नारायणीयम् अष्टादशं दशकं पृथुचरितवर्णनम्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नामा तद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे विहितमना वनं गतोऽभूत्। पापोऽपि क्षितितलपालनाय वेनः पौराद्यै उपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौत्सीत्। सम्प्राप्ते हितकथनाय तापसौगे मत्तोऽन्यो भुवनपति न कश्चनेति त्वन्निन्दा वचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशाम् अनायिवेनः तन्नाशात् खलजनबीरुकै मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्तागे परिमथितात् अतोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः। विख्यातपृथुरिति तापसोपदिष्टैः सूताद्यै परिणुतभाविभूरिवीर्यः वेनार्त्या कबलितसम्पदं धरित्रीम् आक्रान्तां निजधनुषा समामकार्षीः। भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यै समुचितचारुभाजनेषु अन्नादीन् अभिलषितानि यानि तानि स्वच्छन्दं सुरभितनूम् अदूदुहस्त्वम्। आत्मानं यजति मखैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालु शतमख एत्यनीचवेषः हृत्वाश्वं तव तनयात् पराजितोऽभूत्। देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुम् ऐक्षथा स्वयं स्वम्। तद्धत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्टाः सनकमुखान् मुनीन् पुरस्तात्। विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक् पृथुवपुरीश सत्वरं मे रोगौगं प्रशमय वातगेहवासिन्। अत श्रीमन्नारायणीये अष्टादशं दशकं समाप्तं। श्रीहरये नमः। रमारमण गोविन्द गोविन्द। श्रीकृष्णार्पणमस्तु।